हरिः ओम आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्ध्यञ्च हिरण्येन सवितारथेन देवो जातिभुवनानि पश्यन् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि। कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित